ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः पञ्चमोऽध्यायः। श्रीशुक उवाच। द्वारीधुनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधं चत्तोपसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। विदुर उवाच। सुखाय कर्माणि करोति लोको न तहि सुखं वान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः। जनस्य कृष्णाद्विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य। तत्साधुवर्यादिसवर्त्मसंनः संराधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणम्। करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवास्त्र्यधीशः यथा ससर्जाग्र इदं निरीह संस्थाप्य वृत्तिं जगतो विधत्ते। यथा पुनः स्वेख इदं निवेश्य शेते गुहायां सनिवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत्। क्रीडन् विधत्ते द्विजगोऽसुराणां क्षेमाय कर्मण्यवतारभेदहि मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि। यैस्तत्त्वभेदैरधिलोकनाथो लोकान् लोकान् सह लोकपालान् अचीक्लपध्यत्र हि सर्वसत्त्वनिकायभेदोऽधिकृतः प्रतीतः। येन प्रजानामुत आत्मकर्म रूपाभिधानां च भिदां व्यधत्त नारायणो विश्वसृगात्मयोनिरेतच्च नो वर्णय विप्रवर्यः। परावरेषां भगवन् व्रतानि सुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमचुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात्। कस्त्रप्नुयात्तीर्थपदोभिधानात् सत्रेषु वः सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं छिनत्ति। मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुखानुवादैर्मतिर्गृहीतानुहरिः कथायाम्। सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरिः पदानुस्मृतिनिर्वृतस्य समस्तदुःखाप्ययमासु धत्ते। ताच्छौच्य शौच्यान्नविदो नु शोचे हरिः कथायां विमुखानघेन क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथावादगते स्मृतीनाम्। तदस्य कौसारवशर्म दातुर्हरेः कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः।
सवेश्वजन्म स्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्यति पुरुषाणि यानीश्वरः कीर्तयतानि मह्यम्। श्रीशुक उवाच स एवं भगवान् पृष्टः छत्राकौसारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन्। मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनोदोच्छजात्मनः। नैतच्चित्रं त्वयि छत्तर्वादरायणवीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद्भगवान् प्रजासंयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुतात्। भवान् भगवतो नित्यं सम्मतः सानुगस्य यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अत ते भगवन् लीला योगमायोरुबृंहिता विश्वस्थित्युद्भवान्तार्था वर्णयाम्यनुपूर्वशः। भगवानेक आसेदम् अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा दृष्टा नापश्यद्दृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक्। सा वा एतस्य सद्द्रष्टुः शक्तिः सदात्मिका माया नाम महाभाग ययेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्या मधुच्छजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान्। ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जस्तमोऽनुदः सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य स्रच्छया। महत्तत्त्वद्विकुर्वाणाद्दहन्तत्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहन्तत्वाद्विकुर्वाणान् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यतः खं लिङ्गमात्मनः कालमायांसयोगेन भगवद्वीक्षितं नवः नवसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे नीलम्। अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांसयोगतः। ज्योतिषाम्भोऽनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महीं गन्धगुणामाधात् कालमायांसयोगतः भूतानां नभ आदीनां यद्यद्भव्यावरावरं
तेषां परानुसंसर्गाद् यथा संख्यं गुणान् विदुः। एते देवाः कला विष्णोः कालमायांसलिङ्गिनः नानात्वात् स्वक्रियाणि सह प्रोचुः प्राञ्जलयो विभुम्। देवा ऊचुः नमाम ते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोऽञ्जरुसोरुः संसारदुःखं बहिरुत्क्षिपन्ति। धातर्यदस्मिन् भव ईश जीवास्तापत्रयेणोपहता न शर्म आत्मन् लभन्ते भगवस्तवाङ्घ्रिः छायां सविद्यामत आश्रयेम। मार्गन्ति यत्ते मुखपद्मनीडैश्छन्दः सुपर्णैर्षयो विविक्ते यस्याघमर्षो दशरेद्वरायः पदं पदं तीर्थपदः प्रपन्नः। यच्छ्रद्धया श्रुतवत्या च भक्त्या संव्रज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रिसरोजपीठम्। विश्वस्य जन्म स्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसाम्। यत्सानुबन्धे सति देहद्गेहे ममाहमित्यूढदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जम्। तान् वै असद्वृत्तिभिरच्छिभिर्ये पराहृतान्तर्मनसः परेश अथो न पश्यन्त्युरुगाय नूनं ये ते पदन्यासविलासलक्ष्याः। पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्ठधिष्ण्यम्। तथा परे चात्मसमाधियोग बलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमः स्यान्न तु सेवया ते। तत्ते वयं लोकसृच्छयाद्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्मः सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवे ते। यावद्बलिं तेजहरामकाले यथा वयं चान्नमदाम यत्र यथोभयेषां त इमे हि लोका बलिं हरन्तो न मदन्त्यनूहः। त्वं नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराण त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमाददेजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं न स्वचक्षुः परिदेहि शक्त्या देव क्रियार्थे यदनुग्रहाणाम्। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे पंचमोत्सवः श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय। हरि ओम तत्सत्।